नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम्। अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्। मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम्। न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा। तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। यथा हृषीकेशखलेन।